ಎಲ್ರಿಗೂ ನಮಸ್ತೆ. ಓಂ ಸಾಯಿ ಕ್ರಿಯೇಷನ್ಸ್ ಸಾದರಪಡಿಸುತ್ತಿರುವಂತಹ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ವಾಹಿನಿಗೆ ಸ್ವಾಗತ. ನಾನು ನಮಿತಾ ಅಂತರ್ಯ ಶೆಟ್ಟಿ. ವೀಕ್ಷಕರೇ, ನಮ್ಮೆಲ್ರಿಗೂ ಗೊತ್ತಿರೋ ರೀತಿ ಮನುಷ್ಯ ಅಂದ್ಮೇಲೆ ಕಷ್ಟ ಸುಖ ಅನ್ನೋದು ಇದ್ದೇ ಇರುತ್ತೆ, ಏರಿಳಿತ ಅನ್ನೋದು ಇದ್ದೇ ಇರುತ್ತೆ. ಕಷ್ಟ ಬಂದಾಗ ನಮ್ಮೆಲ್ರಿಗೂ ಇರುವಂತಹ ಒಂದೇ ಒಂದು ಆಧಾರ ಅಂತ ಹೇಳಿದ್ರೆ ಅದುವೇ ಭಕ್ತಿ ಮಾರ್ಗ. ಆ ದೇವರ ಆ ಭಗವಂತನ ಮೊರೆ ಹೋಗ್ತೀವಿ ಅಲ್ವಾ? ಶಕ್ತಿಗಾಗಿ ಹನುಮಂತನನ್ನ ಆರಾಧಿಸ್ತೀವಿ, ಧನಕ್ಕಾಗಿ ಲಕ್ಷ್ಮಿಯನ್ನ ಆರಾಧಿಸ್ತೀವಿ, ಜ್ಞಾನಕ್ಕಾಗಿ ಸರಸ್ವತಿಯನ್ನ ಆರಾಧಿಸ್ತೀವಿ, ಶಾಂತಿಗಾಗಿ ಶಿವನನ್ನ ಆರಾಧಿಸ್ತೀವಿ, ಶಾಂತಿಗಾಗಿ ಆತ್ಮಜ್ಞಾನಕ್ಕಾಗಿ ಶಿವನನ್ನ ಆರಾಧಿಸ್ತೀವಿ. ಹೀಗಿರ್ಬೇಕಾದ್ರೆ ಅತ್ತಾವರದಲ್ಲಿ ಉಮಾಮಹೇಶ್ವರನ ದೇವಸ್ಥಾನ ಇದೆ. ಇಲ್ಲಿ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿ ಬಹಳ ಅದ್ಧೂರಿಯಾಗಿ ನಡೆಯಿತು. ಉಮಾ ಮಹೇಶ್ವರ, ಶಕ್ತಿ ಹಾಗೂ ಚೈತನ್ಯ, ಶಿವ ಹಾಗೂ ಪಾರ್ವತಿ ಅಲ್ವಾ? ಈ ದೇವಸ್ಥಾನದಲ್ಲಿ ಹಾಗಾದ್ರೆ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿ ಹೇಗಾಯ್ತು? ಬೆಳಗಿನಿಂದ ರುದ್ರಾಭಿಷೇಕ ಆಗಿರ್ಬೋದು, ಹೀಗೆ ಸಾಕಷ್ಟು ದೇವರ ಆರಾಧನೆ ನಡೀತಾನೆ ಬರ್ತಾ ಇದೆ. ಹೇಗಾಯ್ತು ಆ ಸಂಭ್ರಮ ಸಡಗರ ನೋಡ್ಕೊಂಡು ಬರೋಣ ಬನ್ನಿ.
शङ्कराय शिवाय शिवदाय नमस्ते ध्यानगोल्याय नमः पार्याय रामार्याय नमः प्रदरणाय रोत्रणाय नमः आर्याय दात्याय नमः शक्ताय भेन्याय नमः सिगताय प्रभात्याय नमः इरण्याय नमः प्रपत्याय नमः किंझाय क्षयाय नमः कवर्तने नमः हस्तये नमो रोत्याय विद्याय नमः सत्याय निवेद्याय नमः काट्याय नमः परेक्षाय नमो त्रियाय निर्वेष्टाय नमः पागं सत्याय दस्याय नमः नमो लोप्याय लोप्याय नमः ओर्याय नमः सूर्याय नमः परण्याय नमः हत्याय नमो भद्रमाणाय दामिद्धरे नमाक्षितले प्रक्षितले नमो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो जिन्मत्केभ्यो नमः आनर्हरेभ्यो नमः आमि द्रामेन्द्रोत्पदे दरिद्रं लीललोका येषां पुरुषाणामेषां पशूनां मा भेन्मा रोमो येषां चिन्तनामवदे शिक्षमसत्पिपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे विडानो रुद्रोतनो विनस्तिरा सुन्दमस्मैनेस्तु रक्षाजनो धिजदेव प्रोत्राज सम्यच्छद्दिवरः विडाजर्ते रुद्रस्तवानो अन्यन्ते स्पन्यमं सुरेणाः ऋणो रुद्रस्य हेतुर्गणग्वरद्वेषस्य भरघालो अवस्थिरामगवद्वस्तनुष्वमेघ्नस्तोका मेढत्तमश्वतमशोरस्वरा भवा परमे वृक्षादिधं निराजगत्यं वसानादर्विराजं विभ्रदा विकिरविलोहितमस्ते स्तुभवः यास्ते सहस्रं भेदनोन्यवस्पन्यमं सुराः तासामीशानो भगवत्प्राचीनामकाकृती सहस्राणि सहस्रजोने रुद्रादिभूम्या तेषां सहस्रजोजने वधन्वान् अस्मन्महत्कर्मवेऽन्तरिक्षे भवानि नीरेवाशिगन्धाः सर्वाः हे गच्छेन तस्मन्नरामीनग्रे वाविलोहिताः ये भूतानामधिपतयो ऋषिकास्तवन्तिनः ये अन्नेषु विद्यन्त्यमात्रेषु प्रचोदनाने ये पथाम्पतिरक्षैलपदा ये देवसानि प्रजनन्तिकावन्तो निषङ्गिणः येषाकं सहस्रयोजने वधन्वा नमो रुद्रेभ्यो ये पृथक्याङ्गे परिच्छेदे दिवेषामन्तं वातो वृषभिगवस्तेभ्यो दक्षिणादेतदक्षिणादप्रदेदेतजोनि तेभ्यो नमस्ते नोर्णयं सुरें विष्णोयस्तनोर्देक्षितं भोजं भेदधामि यामहे सुगन्धिं पुष्टिवर्धनं गुरुवार्कविवंशां मृत्योर्मुक्षीमात्रा एते सहस्रबिम्बाधा मृत्यो वृत्तादहन्ते तानि विद्यस्य भागया सर्वार्वयरामहे मृत्तभे स्वाहा मृत्तभे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे रुद्रं मे पाहि देवावृत्तन्तमाङ्गिरः तुम्मेर्भागे भागश्च मे प्रथवश्च मे प्रयजश्च मे प्रतिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे सुरश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे बाणश्च मे ध्यानश्च मे सुश्च मे दत्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे दक्षश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च भवोजश्च मे गदाच मे आत्मा च मे तनोश्च मे धन्मच मे वर्मच मे अङ्गानि च मे स्थानि च मे परोंशि च मे शरीराणि च मे ॐ शान्तिः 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 हर नमः पार्वतीपतये हर हर महादेव
तस्य नव आपुरस्वरिणगतये नारे हेतुमे नट्टमहस्ते मधोवले धनमोदयास्मान् विश्वकस्मविष्मया परिभुजा नमस्ते स्तादधानातदा विष्णवे उभाभ्यां तदे नमो भागभ्यां तव तन्मने परिते धन्मनो हेतिरस्मान् नक्त विष्णा अथो यस्तवारे स्मन्निधे हितं नमो हिरण्यवाघवे सेनान्ये ध्यानमदये नमो नमो वृक्षेभ्यो पठोनां तदये नमो नमः स्वस्मिन्द्राय प्रतीमदेवधीनां तदये नमो नमो मक्षाय विद्याधीनानां तदये नमो नमो हरिकेशायोपवेदिने तेजदाम्बदये नमो नमो रुद्राणातदाविने क्षेत्राणाम्बदये नमो नमः सूरायाहञ्जारवनानाम्बदये नमो नमो रोहितामस्तमदये रक्षाणाम्बदये नमो नमो मन्त्रिणे नाम्बदये नमो नमो भवन्तरे वारिवस्कदायोषधीनाम्बदये नमो नमः घोषाराजदेवतेनाम्बदये नमो नमः कृष्णवीताजधावते तत्त्वनाम्बदये नमः सकमानाय व्याधिनीनाम्बदये नमो नमः कगुभाय शङ्गिणे तेनानाम्बदये नमो नमो निशङ्गिनाय सुरमलेस्कराणाम्बदये नमो नमो वन्ददेवनिवन्तायूनाम्बदये नमो नमो निजैरवे प्रजराजारण्यानाम्बदये नमो नमः स्मकाविभ्यो जिघागुं सद्भ्यो तदाम्बदये नमो नमो सिमद्भ्यो आम्बदये नमो नमः स्नेहिने गिरिजराजगुञ्जानाम्बदये नमो नमः इषुमद्भ्यो नम्राविभ्यश्च वो नमो नमः आनन्दानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आदित्यभ्यो नमो नमः सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमो नमः सिद्धद्भ्यो रावद्भ्यश्च वो नमो नमः समाभ्यश्च वो नमो नमो अश्वेभ्यो शबरिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविद्गन्धेभ्यश्च वो नमो नमो गणाभ्यस्त्रिङ्गुलेभ्यश्च वो नमो नमः सबरिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणवरिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विष्णुभ्यश्च वो नमो नमो भाभ्यश्च वो नमो नमो सिद्धिभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः कतृभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो दन्नभ्यश्च वो नमो नमः गणिभ्यः स्वनिभ्यश्च वो नमो नमः सभ्यश्च वरिभ्यश्च वो नमः नमस्ते
सहस्रं खेदयोन्यपत्मन्यवन्द्रा सहस्राणि सहस्रावाग्भोस्तमहे सावीशानो भवपराजीनार्गाकृते सहस्राणि सहस्रजोरे रुद्राणि भूम्या तेषां सहस्रयोजने मधुमानन्मधे अस्मन्महत्यर्णवे एन्तरिक्षे भव नीलग्रीवाचितकण्ठा सर्वाधाक्रमाकराः नीलग्रीवाचितकण्ठादिवं रुद्रावश्यदाः ये विक्रेषु तस्मिन् जला नीलग्रीवा ये भूतानामधिपतयो विषयासक्तवर्तिनः येनेषु विद्यन्ते पात्रेषु गोधनान् स्वाहा वृत्तवे स्वाहा ओम नमो भगवते रुद्राय वृत्तवे तन्मे भाहि ओम जयस्तंजवाधिवत्तंजमे बन्धश्चमे भावत्तमे वत्तमे वृत्तमे हेमातमे महिमातमे वदिमातमे प्रथिमातमे भस्मातमे द्राघुजातमे वृद्धंजमे वृद्धिष्टमे तंजमे श्रद्धातमे जगत्तमे धनंजमे वदत्तमे त्वजित्तमे क्रीडातमे मोदश्चमे दादंजमे जगिष्ठमांजमे सोत्कंजमे सुगंजमे वित्तंजमे वेत्तंजमे भूतंजमे भविष्यत्तमे सुगंजमे सुपदंजवरद्धंजवरद्धंजमे कप्तंजमे कप्तश्चमे भदश्चमे सुवदिष्टमे संजमे ओम शांति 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 हर नमः पार्वती पतये हर हर महादेव सहस्राख्याय नमः
वृष्याय नमो मेघ्याय विद्युत्याय नमः इन्द्राय वात्याय रेष्म्याय नमो वास्तव्याय वास्तवाय नमः सोमाय रुद्राय नमस्ताम्राय अरुणाय नमः शङ्गाय भीमाय नमो अग्रे वधाय दूरे वधाय नमो हन्त्रे हनीयसे नमो वृक्षेभ्यो हरिकेटेभ्यो नमस्ताराय नमः शम्भवे राय नमः स्कराय नमः शिवाय नमः पागुं सभ्याय हरिताय नमो लोप्याय दोलप्याय नमः भूर्याय सूर्याय नमः प्रणयाय नमः हर्गाय नमो मग्रमाणाय विघ्नते कृपाक्षिरते प्रकृतते भ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्मत्केभ्यो नमः आनर्हतेभ्यो नमः आमि रामेन्द्रस्पदे दरिद्रन्मीननो येषां पुरुषाणां येषां पशूनां मा भेन्मानो वो येषां किञ्चन या ते रुद्रशिवातनो शिवा विश्वाहवेषति शिवा रुद्रस्य वेषति तदा नो दिवसे शिवां रुद्रात्मदे कृत्तिने क्षरद्वेदाय प्रवरामहे मतिं यथा अश्वसद्विपदे चतुष्पदे विष्णुं भक्तङ्ग्रामे अस्मन्ननादुरम् गच्छन्तरोष्टमुनराजते पिता तदश्यामतवरुद्रप्रणीतौ मानो महात्मपदमानोर्भगं मानोक्षन्दपदमान मानो वदे मानो रुद्रभावितो वदेरक्ष्मन्दो नमसामिने आरात्ते गोग्नपदपूर्णज्ञे क्षरद्वीराय सुन्दमस्मेने रक्षाजनोजिगदे प्रोत्राजन्मलच्छद्विवरः सुविश्वरङ्गत्तसदङ्गवानं मृगन्न भीमपवत्मुग्रं प्रणाजर्ते रुद्रस्तवानो नन्दे अस्मन्यवं सुरेनाः नमस्तिरा भगवद्वस्परश्वमेभ्यस्तोदाग्राजं मीडुट्टमशिवतमशिवोरस्वमना भवान् परमे वृक्षादिदन्निदारिकृत्तिम्वसारनागरविनागं बिभ्रदा विकृतविरोहितमस्ते यास्ते सहस्रं भेदयोञ्जपस्मन्यवमन्तुताः श्रावाहुतोत्तमहेतयः तासामीशानो भगवत्परादीनामक सहस्राणि सहस्रजोनेर्द्रादिभूम्या तेषागं सहस्रयोजने वधन्मान् अस्मन्नहत्यण्डवेऽन्तरिक्षे भव नीलग्रीवाश्रितिकण्ठाः सर्वाधःखमातदा नीलग्रीवाश्रितिकण्ठादिमगं रुद्रा उपश्चिताः तस्मिन्नरा नीलग्रीवा विलोहिताः ये भूतानामधुवदनोऽभिषिकारकमत् ये अन्येषु विद्यन्ति रात्रेषु भूतोदनाने ये पथाम्बजरक्षैन मृता ये तीर्थानि प्रजनन् विधावन्तो य एतावन्तश्च भोजागं तत्तरुडोर्त्राविदस्थिरे तेषागं सहस्रयोजने वधन् नमो रुद्रेभ्यो ये पृथिव्यानमे नदामहे स्मृतिमूर्तिवर्धनम् उर्वारुकं सुन्द्रां मृत्योर्मुखीरमामृता ये ते सहस्रमधिकं वाघा मृत्यो वृत्तानि तानि यज्ञस्य मालिका सर्वान् वेदामहे मृत्तवे स्वाहा मृत्तवे स्वाहा ॐ नमो भगवते रुद्राय मृत्तवे मृत्तं मे पाहि ॐ शञ्च मे वजश्च मे प्रजञ्च मे नदामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे गजश्च मे भगश्च मे द्रविणञ्च मे दन्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे सम्मिश्च मे गात्रञ्च मे सोश्च मे क्षीरञ्च मे रजश्च मर्दञ्च मे मृदञ्च मे लक्ष्मञ्च मे नामयश्च मे दीवातुश्च मे दीर्घायुत्वञ्च मे सुगञ्च मे षडञ्च मे शोषाच मे सुदिनञ्च मे मूर्च मे तिष्ठान्तिः हर नमः पार्वतीवदने हर हर महादेव विश्वरूपेभ्यो नमो नमो महद्भ्यः फल्लकेभ्यो नमो नमो रथेभ्यो रथेभ्यो नमो नमो रथेभ्यो सेनानिभ्यो नमो नमः कत्रभ्यः सङ्ग्रहेतृभ्यश्च प्रथमाय नमः शीघ्रियाय नमः भूर्भ्याय नमः स्रोतस्याय नमो ज्येष्ठाय
स्तोक्यानितावसान्याय त्रमोमन्याय गच्छाय नमश्रवाय प्रतिश्रवाय नम आशुरेणाय सूराय यामभिन्दरे नमो पद्मिने नमो रोधिने नमो भिन्दिने नमो नमश्चराय नमो दुःखाय दाहरण्याय नमो शक्तवे प्रभृणाय नमो दूताय प्रहिताय नमो निषङ्गिणे नमते नमस्तेष्णे नमेतानुधे नमस्वानिधाय नमः काट्याय नीत्याय नमस्सोध्याय नमस्याय नमो आद्याय वैषन्ताय नमकोप्याय दाभक्याय नमो वर्षाय नमो मेघ्याय विद्युत्याय नमो इन्द्राय दप्याय नमो वात्याय रेष्म्याय नमो वास्तव्याय वास्तवाय नमस्सोमाय रुद्राय नमस्ताम्राय दारुणाय नमः शृङ्गाय भीमाय नमो अग्रे वधाय दूरे वधाय नमो हन्द्रे हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमो भवेत् नमः शङ्कराय नमस्कराय नमः शिवाय शिवराय नमस्तेत्याय नमोज्याय नमः पार्याय नमादात्याय दादात्याय नमः शुद्धाय भेन्याय नमस्तिकत्याय प्रभात्याय नमः हिरण्याय प्रबुद्धाय नमः किञ्जराय रक्षयाय नमः कवर्धने नमस्तरे नमो गोत्याय रक्षाय नमस्तभ्याय देख्याय नमः काट्याय हृदयाय त्रिदेशाय नमः पादं सत्याय नमो लोक्याय लोक्याय नमो ओर्व्याय नमोर्व्याय नमः पुण्याय नमो देवानां हृदयेभ्यो नमो कीटकेभ्यो नमो विजन्मत्येभ्यो नमः आनर्हदेभ्यो नमामि येषां पुरुषाणां येषां पशूनां न हेर्म रोमो येषां चिन्तना शिवादनो शिवा विश्वाकवे शिवारुद्रस्वे जजीदनानो मृजीवसे रुद्राजपदे खरद्वेराज प्रवरामहे यदा विश्वमदद्विपदे जयुष्पदे विष्णुं विष्टङ्ग्रामे वडानो रुद्रोनो विनिष्कदे खरद्वेराज नमसामिने यच्छन्दनोष्टमनराजते विदातश्यामतवरुद्रपणेनो मानो महान्तमनमानोर्भगं मानोच्छन्दमनमानोक्षितम् मानस्तोकेतन हेमानांशमानो दोषमानो श्रेषु वीरान्मानो रुद्रमामितो वदेन विष्णुन्दो नमसामिने आदात्ते गोक्षं तपोयन दृष्टवानो अन्यन्ते स्मन्यवन्दुदेन परिणो रुद्रस्य हेतुर्मणक्कमलद्वेषस्सन्मघायो नमस्थिरा भगवद्दत्तनिष्ठमेष्टस्तोकार्तनिराज मीडुत्तम शिवतम शिवोदस्समना भव परमे विख्यानितं निराजकस्तम्मदानाचरविनाकुटभदा विकिरविलोहित नमस्ते यास्ते सहस्रं हेतजोन्यमस्तन्निवन्दुताः तासामीशानो भगवत्पदाजी नामक सहस्राणि सहस्रजोरे रुद्राणि भूम्या तेषां सहस्रजोरे धन्वानन्मसे नीलग्रीवाक्षरगण्डा सर्वाधाक्रमाधना नीलग्रीवाक्षरगण्डानिवनं रुद्रावपश्यताः ये वृक्षेषु अस्मिन्नदा नीलग्रीवाविरोहिताः अधिपतयोभिषिकार्कवर्तिनः ये हन्येषु विद्यन्ते पात्रेषु गोदोदन ये पथां नदिरक्षैरपथा ये नेर्तानि प्रजनन्तिकावन्तो निषङ्गिणः च एतावन्तश्चभूराजं दत्तरिषो रुद्रा तेषां सहस्रयोजने वधन्वाजन्मसि नमो रुद्रेभ्यो ये पृथव्याञ्जे खेदे दिविरेषामन्नम्बातो वर्षविजवस्तेभ्यो दरप्राजेत्तदक्षिणादिरप्रदे नेत्तदोदे नेत्तदोत्तास्तेभ्यो नमस्ते नो विष्णोस्तदोत्ते भोजम् ॐ त्र्यम्बकं जडामहे सुगन्धिं पुष्टिवर्धनं गुरुवार्कं मृत्योर्मुक्षीर्भावृताः एते सहस्रबिम्बाढा मृत्योवृत्तानि हन्तवेतानि मृत्तवे स्वाहा मृत्तवे स्वाहा ॐ नमो भगवते रुद्राय मृत्तवे मृत्युं मे पाहि सदाशिवो ॐ ऊर्जमे सोददानमे वयश्चमे रसश्चमे धृतन्तमे मधुजमे रज्जश्चमे कवि हेश्चमे प्रियङ्गमस्तमे नमस्तमे सामागाश्चमे दीवाराश्चमे अस्माकमे ॐ शान्तिः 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 हर नमः पार्वतीपदये हर हर महादेव
विश्वतः अथो अस्मिन्
रुद्राय नीलकण्ठाय शिवाय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्वे जिहान्तपदये नमो नमो वृक्षेभ्यो पशूनां पदये नमो नमः सस्मिञ्जराय त्वजीमते पथीनां पदये नमो नमः व्याधिरेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुत्राणां पदये नमो नमो भवस्य हेत्रे जगदां पदये नमो नमो रुद्राय तदाविने क्षेत्राणां पदये नमो नमः सूताय पदये नमो नमो लोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिदाय कक्षाणां पदये नमो नमो भुवन्दने घोषाय कन्ये देवतीनां पदये नमो नमः कृष्णवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय व्याधिनः व्याध्यानां पदये नमो नमस्य काव्यो दिगागन्धभ्यो पदये नमो नमो शिवभ्यो रत्नञ्जनभ्यो प्रकन्दानां पदये नमो नमः स्नेहिने गिरिजलाय पुलिञ्जानां पदये नमो नमः शिवभ्यो नमो नमो नमः आतङ्गानेभ्यः प्रतिधानेभ्यः नमो नमो नमः आदित्यभ्यो नमो नमोऽस्यभ्यो विद्यभ्यो नमो नमः आसीनेभ्यः शरारेभ्यः नमो नमः स्वभ्यो जाग्रद्भ्यः नमो नमः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमः स्तमनिभ्यः नमो नमः यातिनेभ्यो विविद्धन्नेभ्यः नमो नमः नमो नमः गणेभ्यो गणपतिभ्यः नमो विरूपेभ्यो विश्वरूपेभ्यः नमो महद्भ्यः खुल्लकेभ्यः नमो रथेभ्यो नमो नमस्तकर्भ्यो रथगारेभ्यः नमो नमः नमो नमः सभ्यश्वरिभ्यश्च नमो नमः नमः सर्वाणतमशुभदले नमो नीलग्रीवाय नमः कवर्धने नमस्तये नमः सहस्राक्षाय नमो मेघुत्तमाजले नमदे नमो ह्रस्वाय वामनाय नमो बृहते नमर्षीयसे नमो वृद्धाय प्रियाय प्रथमाय नमः आठवेदाधिराय नमः शीघ्राय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय दापरजाय नमो मध्यमाय दापकल्पाय नमो जघन्याय नमध्याय नमः सौभ्याय काम्याय रक्षेम्याय नमो धैर्याय कल्याय नमस्तोक्याय नामसाम्याय नमो मन्याय शिवाय नमः नमः आहुरेणाय जागुरधाय नमः शूराय ब्रह्मणे नमः रोधिने नमो बिल्विने जगवदिने नमः शुराय नमो दुन्दुभ्याय नाहन्याय नमो धृष्णवे रत्नमृषाय नमो दोताय रक्षहिताय नमो निषङ्गिणे देवतपदे नमस्तेक्ष्णे देवे नमः काट्याय नीत्याय नमः सोत्याय नरस्याय नमो नाट्याय नमः छन्दाय नमः कोप्याय नमः काट्याय स्वरेत्याय नमो हृदयाय ज्येष्ठाय नमः पादं सभ्याय नमः गोप्याय नमः पर्णाय नमः सत्याय नमो धर्माणाय विद्यते चिरदेन प्रत्यदे नमो वक्रिकेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो हुजन्मत्केभ्यो नमः आनन्दहरेभ्यो नमः आमीकेभ्यः रामे अन्धदत्पदे दरिद्रण्येन लोहिता राधे रुद्रशिवातनो शिवा विश्वाहवे शिवारुद्रस्य वे भजेतजानो मृदीवसे इमां रुद्राय तपदे वर्मिने धरत्वेराक्षपरामहे मतिम् स्तमनराजले मानो महान्तमदमानो भगन्मानोत्थन्नमदमानोत्थितं मानो वे रुद्रजीर्षः
सहस्रशीर्षा पुरुषः स्वभूमिं विश्वतो वृत्त्वा पुरुष एवेदनं सर्वम् पुरातत्त्वस्येषादः एतावानस्य महिमा विपादोद्भवदयेत्पुरुषः ततो विश्वं व्यक्रामत् तत्पुरुषेण हविषा ವೀಕ್ಷಕರೇ, ಕ್ಷೇತ್ರದ ಆಡಳಿತ ಮುಕ್ತೇಸರಾದಂತಹ ಶ್ರೀ ಕೇಶವ ಮಳಲಿಯವರು ನಮ್ಮ ಜೊತೆಗಿದ್ದಾರೆ. ಅವ್ರ ಹತ್ರ ಮಾತಾಡ್ಕೊಂಡು ಬರೋಣ, ಬನ್ನಿ ಸರ್. ನಮಸ್ತೆ. ಕ್ಷೇತ್ರದಲ್ಲಿ ಇವಾಗಷ್ಟೇ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿ ಆಯಿತು. ಆ ಸಂಭ್ರಮ ಸಡಗರ ಹೇಗಾಯಿತು? ಕ್ಷೇತ್ರದ ಬಗ್ಗೆ ನಿಮ್ಮ ಎರಡು ಮಾತು. ಹತ್ತಾವರ ಶ್ರೀ ಉಮಾಮಹೇಶ್ವರ ಕ್ಷೇತ್ರ ಮಂಗಳೂರು ನಗರದ ಪುರಾತನ ಶಿವ ದೇವಾಲಯಗಳಲ್ಲಿ ಒಂದು. ಈ ಕ್ಷೇತ್ರದಲ್ಲಿ ಮಹಾಗಣಪತಿ ದೇವರು, ಶ್ರೀ ಗೋಪಾಲಕೃಷ್ಣ ದೇವರು, ಶ್ರೀ ವಿಷ್ಣುಮೂರ್ತಿ ದೇವರು, ಹಾಗೆ ಪ್ರಧಾನವಾಗಿ ಉಮಾಮಹೇಶ್ವರ ಅಂದರೆ ಉಮೆ ಮತ್ತು ಶಿವ ಒಟ್ಟಿಗೆ ಇರುವಂಥ ಕ್ಷೇತ್ರ ಇದು. ಕ್ಷೇತ್ರದಲ್ಲಿ ಮಹಾಶಿವರಾತ್ರಿ ಉತ್ಸವ ವಿಜೃಂಭಣೆಯಿಂದ 5 ದಿವಸ ನಡೀತದೆ. ಮಹಾಶಿವರಾತ್ರಿಗೆ ರಂಗಪೂಜೆ, ಅನ್ನದಾನಾದಿ ಸೇವೆಗಳು, ಅಲ್ಲದೆ ಮಕ್ಕಳಿಗೆ ಸ್ಪರ್ಧೆಗಳು, ಡ್ರಾಯಿಂಗ್ ಸ್ಪರ್ಧೆ, ಭಕ್ತಿಗೀತೆ ಸ್ಪರ್ಧೆ, ರಂಗೋಲಿ ಸ್ಪರ್ಧೆ, ಇಂಥ ಸ್ಪರ್ಧೆಗಳು ನಡೆದು ಅವರಿಗೆ ಬಹುಮಾನ ಕೊಡುವಂಥ ಕಾರ್ಯಕ್ರಮಗಳು, ಅಲ್ಲದೆ ವಿಶೇಷ ಪೂಜೆಗಳು ನಡೀತದೆ. ಅಲ್ಲದೆ ಕ್ಷೇತ್ರದಲ್ಲಿ ಪ್ರತಿ ತಿಂಗಳ ಹುಣ್ಣಿಮೆ ದಿವಸ ಸತ್ಯನಾರಾಯಣ ಪೂಜೆ, ಹಾಗೆ ಪ್ರತಿ ತಿಂಗಳಿಗೆ ಗಣಹೋಮ, ಅಲ್ಲದೆ ಶ್ರೀ ಗಣೇಶ ಚತುರ್ಥಿಯ ಸಂದರ್ಭದಲ್ಲಿ ಗಣೇಶ ಚತುರ್ಥಿ ಉತ್ಸವವನ್ನು ಆಚರಿಸ್ತೇವೆ. 1008 ಕಾಯಿಗಳ ಗಣಹೋಮ, ಹಾಗೆ ಪಲ್ಲ ಪೂಜೆ, ಮಹಾಪೂಜೆ, ಹಾಗೆ ಕೃಷ್ಣ ಜನ್ಮಾಷ್ಟಮಿ ಆಚರಣೆ ಮಾಡ್ತೇವೆ. ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಸಾನ್ನಿಧ್ಯ ಇಲ್ಲಿ ಇರುವುದರಿಂದ ಕೃಷ್ಣ ಜನ್ಮಾಷ್ಟಮಿಯನ್ನು ಸಹ ಆಚರಣೆ ಮಾಡ್ತಿದ್ದೇವೆ. ಅಲ್ಲದೆ ನಾಗರ ಪಂಚಮಿ, ಇಲ್ಲಿ ನಾಗದೇವರ ಸನ್ನಿಧಿ, ಅಲ್ಲದೆ ರಕ್ತೇಶ್ವರಿ ಸನ್ನಿಧಿ ಹಾಗೂ ಪಂಜುರ್ಲಿ ದೈವದ ಸನ್ನಿಧಿ ಸಹ ಈ ಕ್ಷೇತ್ರದಲ್ಲಿ ಇರುವುದರಿಂದ ಪ್ರತಿ ತಿಂಗಳ ಸಂಕ್ರಮಣ ದಿವಸ ದೈವಗಳ ಪರ್ವ ಸಹ ನಡೀತಾ ಬರ್ತಾಯಿದೆ. ಪ್ರತಿ ವರ್ಷ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿ ಉತ್ಸವ. ಇವತ್ತು ಶತರುದ್ರಾಭಿಷೇಕ ಸೇವೆ ನಡೆದು ಆನಂತರ ಮಹಾಪೂಜೆ, ಅನ್ನದಾನ, ಹಾಗೆ ನಾಳೆ ಕಲಶ ಹೋಮಾದಿಗಳು, ಗಣಹೋಮ, ಹಾಗೆ ರಾತ್ರಿ ದೇವರ ಬಲಿ ಉತ್ಸವ ನಡೀತದೆ. ಹಾಗೆ ನಾಳೆ ಕೂಡ ಅನ್ನದಾನ ಸೇವೆ ನಡೀತದೆ. ಈ ರೀತಿ ಈ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿ ಉತ್ಸವವನ್ನು ವರ್ಷ ಪ್ರತಿ ಬಹಳ ಸಂಭ್ರಮದಿಂದ ಆಚರಣೆ ಮಾಡ್ತಾಯಿದ್ದೇವೆ. ಶಿವರಾತ್ರಿ ಸಹ 5 ದಿವಸ ಬಹಳ ಸಂಭ್ರಮದಿಂದ ಆಚರಣೆ ಮಾಡ್ತಾಯಿದ್ದೇವೆ. ಸಂಭ್ರಮ ಇದು ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿಯಲ್ಲಿ ಏನು ವಿಶೇಷ ಇತ್ತು? ಯಾವುದೆಲ್ಲ ಪೂಜೆ ಇತ್ತು? ಮುಖ್ಯವಾಗಿ ಇವತ್ತು ಶತರುದ್ರಾಭಿಷೇಕ ಆಗಿ ದೇವರಿಗೆ ಅಭಿಷೇಕ ಆಗಿ ಮಹಾಪೂಜೆ, ಹಾಗೆ ಅನ್ನದಾನ, ರಾತ್ರಿ ಮಹಾಪೂಜೆ, ಹಾಗೆ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಗಣಹೋಮ, ಕಲಶ ಹೋಮಾದಿಗಳು, ದೇವರಿಗೆ ಅಭಿಷೇಕ, ಆಮೇಲೆ ಮಹಾಪೂಜೆ, ಅನ್ನದಾನ ಸೇವೆ, ರಾತ್ರಿ ದೇವರ ಬಲಿ ಉತ್ಸವ ನಡೀತದೆ. ರಾತ್ರಿ ಬಲಿ ಉತ್ಸವ ನಡೆದ ಬಳಿಕ ಅನ್ನದಾನ ಸೇವೆ ಸಹ ನಡೀತದೆ. ಧನ್ಯವಾದ ಸರ್. ಧನ್ಯವಾದ. मुखं बाहु
महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपेण अजायमानो बहुधा विजायते परिजानन्ति योनिम् पदेशेनां पदमिच्छन्ति मेधतः देवेभ्यः आरभते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुद्राय ब्राह्मणे ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् दैवं ब्राह्मणो विद्यात् तस्य देवा असन्मुखे इष्टदे लक्ष्मीस्तवत्नो अहोरात्रे पार्श्वे छत्राणि रूपम् अश्विनो व्याप्तम् निष्टं मनिषाणा अवं मनिषाणा सर्वं मनिषाणा ॐ दक्षिणो रावणेमहे दातुं यज्ञाय धातुं यज्ञवदने स्वस्तिरस्तु नः वस्तुर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 आभिर्गेर्भिर्यदतो न पूर्णमाप्यायः हरिभो वर्धमानः यदा स्तोत्रभ्यो महिगोत्राजुजासि भोजिष्ठभाजो अधमे श्याम ब्रह्मप्रावाविष्णुतन्नो वाहासीत् ॐ शान्तिः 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 पार्वतीपदये हर हर महादेव
ವೀಕ್ಷಕರೇ, ನೋಡಿದ್ರಲ್ಲ, ಅತ್ತಾವರದಲ್ಲಿರುವಂಥ ಉಮಾಮಹೇಶ್ವರನ ಕ್ಷೇತ್ರದಲ್ಲಿ ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿಯ ಸಂಭ್ರಮ ಹೇಗಿತ್ತು, ಸಡಗರ ಹೇಗಿತ್ತು, ಏನು ಕ್ಷೇತ್ರದ ವೈಶಿಷ್ಟ್ಯ ಅನ್ನೋದು ಇದಾಗಿತ್ತು. ಪುನಃ ಪ್ರತಿಷ್ಠಾ ವರ್ಧಂತಿಯ ಸಂಭ್ರಮ ಸಡಗರ ಇದೇ ರೀತಿ ಸಾಕಷ್ಟು ಭಕ್ತಿ ರಿಲೇಟೆಡ್ ವಿಡಿಯೋಸ್ ನೀವು ನೋಡಬೇಕಾದಲ್ಲಿ ನೀವು ಮಾಡಬೇಕಾಗಿರೋದಿಷ್ಟೇ, ಭಕ್ತಿ ಸಂಜೀವಿನಿ ವಾಹಿನಿನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ. ವೆಬ್ಸೈಟ್ ಕೂಡ ಲಾಂಚ್ ಆಗಿದೆ, ವೆಬ್ಸೈಟ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ. ಮುಂದಿನ ಒಂದು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭೇಟಿಯಾಗೋಣ. ನಮಸ್ಕಾರ.